कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं। सर्वेभ्यः हृत्पूर्वक नमस्काराः। प्रथमदिनं वयं संस्कृतसाहित्यस्य विविधप्रकाराणां परिचयं प्राप्तवन्तः। द्वितीयकक्षायां श्रीवेदान्तदेशिकानां कृतीनां तत्रापि स्तोत्रकाव्येषु कविताकौशलं वयं दृष्टवन्तः। अद्य किञ्चित् गद्यकाव्यस्य विषये पश्यामः। भीताः कृपया भीताः न भवन्तु। यथा just as when you are learning to prepare some delicacy in the recipe, the ingredients will be given, the quantity will be given, then you start doing that paka. So yeshah api ekah pakah eva. That is physical food, this is mental food. Ataha kripaya kinchit सावधानतया शृण्वन्तु। कष्टं किञ्चिदपि नास्ति। मध्ये मध्ये आङ्ग्लभाषायामपि वदामि। गद्यकाव्यस्य परिचयं कारयामि। तत्सर्वं यदा वेदिका सिद्धा अस्ति, when the stage is set, अनन्तरम् अस्माकं तद् अतीव सुगमं भवति अस्माकं प्रयाणम्। अतः तथा कुर्मः। गद्यस्य काव्ये श्रव्यकाव्यं दृश्यकाव्यम् इति विभागद्वयम् अस्ति प्रधानतया। तत्र श्रव्यकाव्ये पद्यं गद्यं चम्पूः इति प्रथमदिने उक्तवती। गद्यम् अत्र अस्य अर्थः गद् इति व्यक्तायां वाचि इति अस्ति। द आर्टिकुलेट स्पीकिंग ऑफ अ पोएट तत् गद्यद्वारा प्रकाश्यते। गद्यं कवीनां निकषं वदन्ति। निकष इज द टच स्टोन, कसौटी इति हिंदी भाषायां वदन्ति। तस्य कारणम् एवम् अस्ति, यतः पद्यरचनायां नियमाः बहु सन्ति। छन्दोबद्धः भवेत्, तत्र अतः पदानां योजनमपि तथैव भवेत्, तदनुगुणम् एवं भवति। अत्र तु किं भवति इत्युक्ते तथा नियमाः न सन्ति। कवेः स्वातन्त्र्यम् अस्ति। यदा स्वातन्त्र्यम् अस्ति तदा अतीव कष्टकरमपि भवति। अतः अत्र गद्यरचनायामेव कवेः कवित्वस्य तत् निकषः, निकषोपलः इत्युक्ते by seeing the gadya of a poet, his true mastery over the language can be made out. अनन्तरम् अमरकोशे अपादः पदसन्तानः गद्यम् इति अमरसिंहः वदति। अपादः, पादः इत्युक्ते पद्ये एकैक पंक्तिः पादः इति उच्यते। अपादः पदसन्तानः, पदानां बहूनां पदानाम् अत्र समूहः वर्तते, तादृशं गद्यम् इति वदामः। अनन्तरं गद्यस्य मूलम् अस्माकं भारतीयानां सर्वेषां साहित्यप्रकाराणां मूलस्रोतः, द ऑरिजिन इज वेदाः एव। वेदेषु कृष्णयजुर्वेदः तत्र गद्यात्मकः अस्ति इति अस्ति। ब्राह्मणाः, द एक्सप्लेनेटरी वर्क ऑन द संहिता पार्ट, द मंत्रास ऋक् यजुः साम एंड अथर्व, ते अपि गद्यरूपेण सन्ति। भाष्य ग्रंथाः, भाष्य इज द कमेंटरी रिटन फॉर ऑल दिस उपनिषद, आरण्यक एंड अदर वैदिक लिटरेचर, ते अपि सामान्यतया गद्यरूपेण एव सन्ति। दर्शनग्रन्थाः तत्र वेदान्त, न्याय, वैशेषिक एवं एते अपि गद्यरूपेण एव सन्ति। तत्र वेदांत ग्रंथेषु श्री भगवद् रामानुजाचार्याणां गद्यत्रयम् अतीव प्रसिद्धं। श्रीरंगगद्यं,
शरणागतिगद्यं वैकुण्ठगद्यम् इति। अनन्तरं षष्ठशतके अस्माकं सामान्यलौकिकसाहित्ये पश्यामः चेत् सुबन्धुः, दण्डी, बाणः एते गद्यकाव्यस्य रत्नत्रयम् इति वक्तुं शक्यते। सुबन्धुः इति सः वासवदत्ता इति गद्यं रचितवान्। दण्डी दशकुमारचरितम् इति रचितवान्। बाणस्य कादम्बरी तु अतीव सुप्रसिद्धा अस्ति। वासवदत्ता इति काव्यं तु तत्र एकैकम् अक्षरमपि श्लेषयुक्तं, श्लेषचमत्कारयुक्तं। श्लेष इस् द figure of speech where each word conveys more than one meaning. तत्र वासवदत्ता इति कन्दर्पकेतुः वासवदत्तयोः प्रणयप्रसङ्गमधिकृत्य रचितं गद्यकाव्यं तत्। तदेव प्रथम लौकिकसाहित्ये प्रथमगद्यकाव्यं सुबन्धोः वासवदत्ता इति। अनन्तरं दण्डी दशकुमारचरितम्, अनन्तरं तस्य अवन्ती कथा इति एका अस्ति। काव्यादर्श इति लक्षणग्रन्थम् एकं लिखितवान्। The very best part in Sanskrita literature is there are so many lakshana granthas which educate the future poets. What is a uttama kavya, what is a madhyama kavya, what is a adhama kavya. Adhama kavya ityukte the which is not mainly more of show off by the poet. Uttama kavye rasa pradhanam bhavati, tadvishaye eva bahu charchaah. If you look at the lakshana grantha history, then it's really amazing, and this has not happened in any other language in the world. So much of lakshana granthas, khandana, mandana, tadrisha ekah likhati kavyasya atma rasaha iti, anyaha vakrokti iti vadati, anyaha dhvani iti vadati. Likewise, there are so many discussions that have happened and they have presented. And the work, the names given to them also, they are very beautiful. Dandinaha kavyadarshaha, adarsha ityukte darpanaha, काव्यस्य दर्पणः एषः इति। अनन्तरं विश्वनाथस्य साहित्य दर्पणम् इत्येव अस्ति तस्य। आनन्दवर्धनस्य ध्वन्यालोकः, वक्रोक्तिजीवितं, काव्यमीमांसा, काव्यप्रकाशः, एवं भिन्न भिन्न लक्षणग्रन्थाः सन्ति। गद्येषु कथा आख्यायिका विभागद्वयम् अस्ति। कथा इस् यूजुअली the poet's imagination, imaginary story, and then akhyayika, it's something like an autobiography. etadvayamapi gadyakavyeshu eva antarbhavati. बाणस्य कादम्बरी तु अत्र दण्डिनः दशकुमारचरितं, दश राजकुमाराः न सन्ति, 8 सन्ति। तेषां भिन्न भिन्न ते यात्रां कुर्वन्ति, तेषाम् अनुभवकथनं, तेषां चातुर्यं सर्वं तत्र पश्यामः। बाणस्य कादम्बरी, कादम्बरी विषये किं वदामि, कादम्बरी रसज्ञानाम् आहारोऽपि न रोचते। Bana has been he has set a standard for Gadya Kavyas. This is a line which is very famous to tell about Shlesha Alankara. Atra Kadambari Rasajnanam Aharopi न रोचते इति एकं वाक्यं। तद्विषये प्रसिद्ध कादम्बर्याः प्रसिद्धिः। कादम्बरी इत्युक्ते अर्थद्वयम् अस्ति। A novel is also called as Kadambari, and Kadambari ityukte madhyasya, alcohol, intoxicating drink is also called as Kadambari. Tatra Kadambari rasajnanam aharopi na rochate. Yaha Kadambari iti Banabhattasya kavyam, gadya kavyam yada patitum arambam karoti, tasya manaha संपूर्णतया गद्यकाव्ये एव संलग्नः भवति। तस्य आहारविषये, अन्य किमपि बाह्य सुखविषये चिन्ता एव न भवति। आहारः अपि न रोचते इति एकः अर्थः। द्वितीयः अर्थः मम अनुभवः नास्ति, केवलं वदामि। कादम्बरी रसज्ञानां ये मद्यपानं कुर्वन्ति तेषामपि ते तत्रैव मदोन्मत्ताः भवन्ति। आहारविषये, आहारः अपि तेभ्यः न रोचते। आहारस्य रुचिः अपि
तैः न ज्ञायते इति अर्थद्वयम् अस्ति। बाणभट्टस्य विषये एका कथा अस्ति। सः कादम्बरी इति तत्र कादम्बरी सम्पूर्णतया भिन्न भिन्न तत्र किम् उज्जयिनी वर्णनम् एकैकवाक्यमेव it runs 2 pages, one or 2 pages, that Ujjayini Varnanam evamev bhinna different styles of writing you can experience when you see all these works. Banabhattah Kadambari iti gadyam arabdhavan. पूर्वभागः उत्तरभागः अस्ति। सामान्यतः वदन्ति केवलं पूर्वभागं बाणभट्टः रचितवान्, उत्तरभागं तस्य पुत्रः भूषणभट्टः रचितवान् इति श्रूयते। तत्र एका कथा अस्ति। बाणभट्टः यदा गद्यकाव्यस्य रचनाम् आरब्धवान् तद् केवलम् अर्धं जातमासीत् कथायाः। इट्स् स्टोरी आफ् 3 Janmas. All recent movies, whatever you take, they are inspired by our Samskrita literature. Tatra saha asvastah jatah. Tasya manasi chinta kaha mama tasya putradvayam अथवा अन्ये पुत्राः अपि आसन्। केवलं पुत्रद्वयोः विषये आगच्छति। सः पुत्रौ आहूय गृहस्य पुरतः एकः वृक्षः आसीत्। सः एतद् ज्ञातुम् इच्छति स्म, कः मम कादम्बरीम् अग्रे एतया शैल्या एव कः सामर्थ्येन अनुवर्तते इति तस्य तेन ज्ञातव्यम् आसीत्। अतः सः किं करोति, एकं वृक्षं दर्शयित्वा पुत्रं प्रथमपुत्रं वदति, तत्र वृक्षः अस्ति, तद् वृक्षं वर्णयतु इति वदति। सः तत्र वृक्षं कथम् आसीत्, तत् शुष्कम् आसीत्। सः वदति शुष्कं काष्ठं तिष्ठत्यग्रे इति वदति। शुष्कम्, इदानीं वृक्षः शुष्कः जातः, इदानीं वृक्षः इति नास्ति, काष्ठम्, इट इज जस्ट अ log of wood, dry log of wood. शुष्कं काष्ठं तिष्ठति अग्रे इति वदति सः ज्योतिर्विद्या पारंगतः, तर्कशास्त्रप्रवीणः, तर्ककर्कशभाषया शुष्कं काष्ठं तिष्ठत्यग्रे इति वदति। अनन्तरं द्वितीयपुत्रः भूषणभट्टः, सः तमेव वृक्षं नीरसतरुरिह विलसति पुरतः इति वदति। अर्थः उभयत्र समानः एव। तत्र सः शुष्कः इति उक्तवान्, एषः नीरसतरुः, तत्र वृक्ष शब्दमपि एषः न प्रयुक्तवान्। नीरसतरुरिह विलसति पुरतः। नीरसतरुः इति तत्र किमर्थं, पूर्वं सः वृक्षः रसभरितः आसीत्, पर्णैः फलैः सर्वं नित्य हरिद्वर्णपत्रैः अतीव रमणीयम् आसीत्। इदानीं प्रायः सः सत्वं सर्वं सत्वः सः वृक्षः नीरसः जातः, रसहीनः जातः। नीरसतरुरिह विलसति पुरतः। तद् श्रुत्वा बाणभट्टस्य महान् आनन्दः भवति। एषः एव अस्याः कादम्बर्याः अग्रिमभागं, द्वितीयभागं स एव अत्यन्त सामर्थ्येन लेखितुं शक्तः इति, अनन्तरं स एव लिखति इति अस्ति कथायाम्। अनन्तरं सः अपि वदति, सः पुत्रः वदति, अहं यया शैल्या मम पिता लिखितवान् तया एव शैल्या अहमपि पितुः मार्गदर्शने लिखित्वा कादम्बरीं पूर्णतया तद् लिखितवान् अस्ति। अस्मिन् विषये अहं गर्वेण न वदामि, विनम्रतया सः वदति, मम पित्रा या शैली आदृता तया एव शैल्या अहमपि लिखामि इति सः वदति। तत्र स बाणभट्टस्य कादम्बर्याः विषये सर्वम् अस्ति। बाणभट्टस्य कादम्बर्यां
Suryodaya, Suryasta Varnanam. He's a great, who can read the minds of people. Prakriti Chitranam asti, Manava Swabhava Chitranam asti. Ataha बाणस्य विषये एका उक्तिः अस्ति, बाणोच्छिष्टं जगत् सर्वम्. उच्छिष्टम् इत्युक्ते कन्नड भाषायां एंजल इति वदामः. That has been that you spit out इत्युक्ते that you taste and then you spit out. एचल यत् सर्वम् अस्ति लोके यद् दृश्यते तत् सर्वं बाणेन तत् सर्वं तस्य आस्वादनं कृत्वा तद् अनन्तरं तद् उच्छिष्टम्. अतः जगति यत् सर्वम् अस्ति बाणोच्छिष्टम् इति तस्य विषये प्रसिद्धिः अस्ति. अस्तु, अग्रे पश्यामः. गद्यस्य शैली. गद्यस्य किं वदन्ति, गद्यस्य शैली चतुर्विधाः सन्ति. तत्र अत्रैव अस्ति, साहित्यदर्पणकारः अत्र एवं वदति, वृत्तबन्धोञ्जितं गद्यं मुक्तकं वृत्तबन्धि च भवेदुत्कलिका प्रायं चूर्णकं च चतुर्विधम्. भीताः न भवन्तु. अहं बहु एतद् गद्यविषये बहु न वदामि, यतः एतद् आवश्यकम्. I want to tell this and bring it to your notice because you come across different styles in this Raghuveera Gadya. Some are very simple and some are they are very, very long. So you should know how a Gadya has, it is not style, different ways of portraying a Gadya. Some poets, they take all the four in their Gadya. Some they take only one style. तत्र चतुर्विधाः सन्ति. वृत्तबन्धोञ्जितं गद्यं मुक्तकं वृत्तबन्धि च भवेदुत्कलिका प्रायं चूर्णकं च चतुर्विधम् इति अस्ति. तत्र मुक्तकम् इत्युक्ते समासरहितं. तत्र पदानि एकैकपदानि, अतीव दीर्घपदानि न भवन्ति, समासाः न भवन्ति. अत्र अस्मिन् रघुवीरगद्ये स्वामिन् इति अस्ति, वीर इति अस्ति. अस्माकं एवं किं केवलम् एतदेव एकं सम्बोधनं वा? यतः अग्रे यदा दर्शयामि एतदपि एकमेव पदम्, एतदपि एकं पदम्. अत्र पश्यन्तु, बहु लघु अस्ति. मुक्तकम् इत्युक्ते केवलं the words are individually used. This even in Banas Kadambari, यदा महाश्वेतायाः शोक प्रकटन सन्दर्भे, when she is expressing her grief, grief means naturally words will not be, they will not flow like with that fluency will not be there. अतः परिस्थिति तत्र कथायाः अनुगुणं शैल्यामपि व्यत्ययः भवति. They take two different styles. अत्रापि देशिकैः भिन्न भिन्न शैल्यः स्वीकृताः. स्वामिन् इति वीर इति अस्ति. तद् मुक्तकस्य उदाहरणं केवलं I just want to show you that you come across all these sambodhanas. Some appear to be very simple, some appear moderate, and some are a bit tongue twisting. अतः तस्य परिचय, तस्य ज्ञानं प्राप्नुवन्तु. When you are studying a gadya, you should know what are all the different parts in a gadya. So the second one is वृत्तबन्धि. क्षम्यतां, तत्र वृत्तगन्धि इत्यपि अस्ति. वृत्तबन्धि प्रायः एतदपि अस्ति. अत्र किम् अस्ति इत्युक्ते वृत्तम् is the chandas. Chandas is called as वृत्तम्. वृत्तगन्धि इत्युक्ते it will have when you listen to that, you feel like you are listening to a padyam. संस्कृतभाषायाम् अधिकतया पद्यमेव तत्र स्मरणशक्तेः आनुकूल्यं वा भवतु. तत्र everything, whether it is Ayurveda, all these the shastras that are helpful for the mankind, everything rasayana shastra, jyotish shastra, sarvam पद्यरूपेण एव अस्ति. तत्र कारणं प्रायः पद्यस्य पठनेन
स्मरणशक्तेः अपि सौलभ्यम् अस्ति तत्र। एकैक इदानीं सुश्रुतसंहिता पद्यानि पठन्तु, तद् ये पठन्ति तेषाम् अनन्तर उपयोगाय अपि इट्स् स्मरण सुलभ उपायार्थं पद्यरूपेण वदन्ति. So this appears like this. When you listen to that, it gives the feeling that you are listening to a vritta or a chandobadha padyam. Atra pashyantu. दूषण जलनिधि शोषण तोषित ऋषिगण घोषित विजय घोषण. तत्र दूषण जलनिधि शोषण तोषित ऋषिगण घोषित विजय घोषण यदा श्रूयते तदा ओ पद्यं वा मध्ये इति भासः. इट जस्ट अपीयर्स, नाट् पद्यं, तदपि संबोधनमेव. अनन्तरं तृतीयम् उत्कलिका प्रायम्. अत्र तु दीर्घ समासाढ्यं. समासः कः इति वदामि अद्य. वेदर इट्स स्ट्रेंथ और वीकनेस अहं न जानामि. यदा वयं पाठयामः तदा एवं चिन्तयामः श्रोतारः किमपि न जानन्ति इति. अहं जानामि भवन्तः सर्वे चतुराः वैयाकरण पंडिताः इति. Tathapi, if there are 2 or 3 who do not know what is a samasa, for their sake I am telling, I am just giving a brief introduction about samasas. Those who know, you pretend that you do not know anything. Yada aham vadami, tada evam abhinayam, tat kevalam evam ahamappi na janami, prathamavaram etat sarvam shrunomi iti, tadrashya bhavanaya eva shrunvantu. अस्तु, उत्कलिका प्रायम् इति अस्ति. अत्र दीर्घ समासाढ्यम्. आढ्यम् इत्युक्ते दीर्घ समासेन श्रीमन्तं धनिकम् इत्युक्ते तत्र बहु समासाः सन्ति. तस्य उदाहरणमपि अस्ति. अत्र अहल्या शाप विमोचन प्रसंगे तस्य केवलम् एकं संबोधनं रामस्य. तत् पठामि. जडकिरण शकलधर जटिल नटपति मकुटतट नटनपटु विबुध सरिदति बहुल मधुगलन ललित पदनलिन रज उपमृदित निजवृजिन जहदुपल तनुरुचिर परम मुनिवर युवति नुत. युवति नुत. नुत इति क्रियापदम्. तत्र सर्वं केवलम् एकपदम्. तत्र प्रारम्भे पश्यन्तु स्वामिन् इति अस्ति, वीर इति अस्ति. तदपि रामस्य सम्बोधनमेव. द्वितीयमपि सम्बोधनम्, एतदपि सम्बोधनमेव. किन्तु अत्र दीर्घसमासाः सन्ति. एकमेव पदं बहु, इट्स् अ काम्पौण्ड्. Actually, when you compare Sanskrita grammatical technical words with English, it's very difficult. Compound, I do not know what's the meaning of a compound, but it's a very precise way of telling. You are not meaning wise, it will not affect. But the word, this is the beauty in Sanskrita language, where without samasas you cannot express anything, and with samasa, very beautiful way of expression. Aham अन्यानि उदाहरणानि अपि दर्शयामि. तद् उत्कलिका प्रायस्य सः दीर्घसमासाढ्यम् इति. चूर्णकम् इति चतुर्थ शैली. अल्पसमासकम्. अत्र अति दीर्घसमासाः न भवन्ति. पश्यतु, अत्र असहायशूर इति रामस्य सम्बोधनम्. असहायशूर, अत्र अतीव एतद् न सहायशूरः, असहायशूरः. सत्यव्रता, यस्य सत्यं व्रतं यस्य सः इति. अनन्तरं दिनकर कुलकमल दिवाकर. एवं अत्र बहु समासाः न भवन्ति, तथापि भवन्ति समासाः. एवं चतुर्विधाः सन्ति. गद्ये मुक्तकं, वृत्तगन्धि अथवा वृत्तबन्धि, उत्कलिका प्रायं, चूर्णकं. तत्सर्वं मिलित्वा गद्ये कवेः स्वातन्त्र्यम् अस्ति. सः यदिच्छति तद् अधिकं कर्तुं शक्यते, अथवा केवलया एकया शैल्या अपि तस्य स्वातन्त्र्यम् अस्ति.
अस्तु अत्र एतद् अत्र दर्शयितुम् इच्छामि किमर्थं समासः एतद् आवश्यकम् इति अस्तु ओजस् समास भूयस्त्वम् एतत् गद्यस्य जीवितम् तत्र ओजः समास भूयस्त्वम् एतत् एतत् इत्युक्ते ओजस् समास भूयस्त्वम् गद्यस्य जीवितम् इति उच्यते ओजः इत्युक्ते जस्ट एज वी हैव गुण सत्व रजस् तमस् सत्व रजो तमो गुणाः सन्ति अहम् उक्तवती काव्यस्यापि काव्यपुरुषस्यापि भिन्न भिन्न गुणाः सन्ति प्रसाद गुणः अस्ति ओजो गुणः अस्ति देयर आर डिफरेंट स्टाइल्स different virtues actually these are just as we have attributes these are the attributes of a kavya ओजः what is the meaning of ओजो गुण इत्युक्ते तत्र दीर्घ समासाः भवन्ति आरम्भे गद्यकाव्ये वैदिकसाहित्ये यत् गद्यम् आसीत् तत् अतीव सुकुमारशैल्या अतीव सरलशैल्या आसीत् the style of the poetries it has undergone a tremendous change because of so many factors अत्र देशिकानां शैलीम् अपि पश्यामः चेत् अतीव सरल वाल्मीकि रामायणस्य या शैली अस्ति तथा नास्ति अत्र पदानां तत्र तद्दिने उक्तवती त्रयोदशशतके कीदृशम् आसीत् समाजस्य परिस्थितिः कीदृशी आसीत् इति मे बी इवन् द लैंग्वेज नीडेड दट sort of कर्कश पद प्रयोगः if you listen to these patriotic songs तत्र किम् अस्ति उत्साहवर्धक तत्र यदा श्रूयते तत् गीतं देशभक्तिगीतं श्रोतॄणां मनसि देशभक्तिः जागृता भवति तादृशी शक्तिः पदेषु अस्ति तथैव अत्रापि प्रायः तत्र अभीतिस्तवः इति अस्ति that is to give the people an assurance that God is definitely there भीतिः मास्तु सः रक्षति इति देशिकानां भाषा प्रयोगः पद किञ्चित् तत्र कोमलता अपि अस्ति किन्तु काठिन्यम् अपि अस्ति तादृशशैली अस्ति तत्र कारणं समासभूयस्त्वं समासाः सन्ति समासः इत्युक्ते किं संक्षेपः you can call it as a brief representation or precision समासनं पदयोः अथवा पदानां च एकपदीकरणं पदद्वयं तु आवश्यकमेव बहूनि पदानि अपि मिलित्वा एकपदं यदा भवति सः समासः इति तत्र समासे भिन्न भिन्न प्रकाराः सन्ति प्रायः सौम्या भगिन्याः समास कक्षां ये गतवन्तः भवतां समासस्य विषये अधिकज्ञानमेव अस्ति इति मन्ये अहम् अधिकं समासविषये न वदामि केवलम् उदाहरणद्वारा कथं समासाः संस्कृतपद्येषु अथवा गद्येषु ते कथं चमत्कारं कुर्वन्ति चमत्कारम् इत्युक्ते बहु यदा तत्र विस्तरेण यत्र वक्तव्यमस्ति तद् अतीव एकेन एव पदेन वक्तुं शक्यते that's the beauty of this language एतद् अत्र पश्यामः एषः गणेशस्तुतिः प्रायः सर्वे जानन्ति एव अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तम् उपास्महे केचन अनेकदन्तम् इति वदन्ति इदानीं यदि तथा वदन्ति इदानीं तत्र परिष्कारं कुर्वन्तु अनेकदं दम् इत्युक्ते मकारस्य लिप्स् टच danta when you tell you need not the lips do not touch अनेकदं तं भक्तानाम् एकदन्तं तत्र एकदन्तम् उपास्महे अत्र पदं प्रथमपदम् अगजानन पद्मार्कम् प्रायः आङ्ग्लभाषया यदा एतस्य अर्थः पठ्यते I salute Lord Ganesha who brings joy to Parvati's who brings joy to Parvati, who is the giver of many boons and who has one tusk, Ekadanta,
I bow to him, or we meditate upon, we salute, ahar सर्वदा इति सामान्यतया वक्तुं शक्यते। किन्तु यदा संस्कृतभाषया तस्य रसास्वादं कुर्वन्ति, अत्र इदानीं पदानि पश्यामः। अगजानन पद्मार्कम् इति एकं पदं। तत् पदं कथम् एकपदं जातम् इति अत्र अहं दर्शयितुम् इच्छामि। तत्र अगः इति एकं पदम्, अगजा इति अनन्तरं भवति अगजानन, अगजानन पद्म, अगजानन पद्मार्कः, अनन्तरं तम् अवनै, अवनन्नु इति तत् the second case is used here because we are Ganesha is the object of worship or salutation, so we are taking the dvitiya vibhakti. इदानीम् अत्र पश्यामः, अगः इति प्रथमपदम्। अगः इति पर्वतस्यापि अस्ति, अनन्तरं वृक्षस्यापि अस्ति। बट डिपेंडिंग संस्कृत इज लैंग्वेज प्रॉपर्टी बेस्ड लैंग्वेज। वृक्षस्य पादपः इति पदम् अस्ति। पादः इज द लेग और फीट। पादैः पिबति। वृक्षः किं करोति? इट सक्स, इट टेक्स द न्यूट्रिएंट्स थ्रू द रूट्स. The root is the pada for the tree. Therefore, padapaha is the name of a tree, which is, and even all the names, 32 names of water, there are different properties of water has been told there. Atrapi agaha ityukte atra parvataha iti. Parvataha kaha? Himavat parvataha. Na gacchati iti agaha. Prathama bhage tatha asti. Agaha ityukte parvataha. पर्वतः। इदानीं पार्वत्याः विषये अहम् उक्तवती, समासः अर्थेन सह गच्छति। अतः अत्र पर्वतः इत्युक्ते हिमवत् पर्वतः। ज इति यदा अग्रे नामपदस्य अनन्तरं यदा एतत् भवति तत्र जाता, पर्वते जाता। अग्रजः, अनुजः इति पदानि वयम्, अग्रजा इज एन एल्डर ब्रदर, अनुजः इति रामानुजः, लक्ष्मणस्य रामानुजः इति अस्ति। अनुजः इत्युक्ते पश्चात् जातः। and all the names of water, when you put ja to that, it becomes the name of lotus. Vanaja, Neeraja, Ambuja, Varija, like this. You can keep on playing with words actually. Astu, atra agaja ityukte अगे जाता, पर्वते जाता, का सा पार्वती। अनन्तरम् अगजाननम्, तृतीयपदं किम्? अगजाननम्। आननम् इत्युक्ते मुखम्, मुखस्यापि वक्त्रम्, आननं वदनं, मुखमिति हास्यं, गजास्य गजमुख, गजानन, गजवदन, एवं वदामः। एकैक स्तोत्राणां पठनेन कथं भाषा वर्धते इति अहम् अत्र वदन्ती अस्मि। गणेशस्य स्तोत्रे एव एकत्र गजवदन इति भवति, एकत्र गजमुख, गजवक्त्र, एवं भवतां संस्कृत पदानां वर्धनार्थं, ज्ञानवर्धनार्थं केवलं तत्र किं करणीयम्? अवधानं दातव्यम्। ओहो, एवम् अस्ति, अत्र वदनम् इति अस्ति, अत्र मुखम् इति अस्ति, वक्त्रम् इति अन्यत्र अस्ति। Sanskrit is the easiest language provided you know that technique to apply. भवन्तः सर्वे बहु स्तोत्राणि जानन्ति। As elderly people, as grown-ups, we would have learned so many things. Only thing is you have to apply it in the right place. Agajananam, agajayaha ananam. Atra agajayaha पार्वत्याः इति षष्ठी विभक्तिः अस्ति। अगजायाः आननम् इत्युक्ते पार्वत्याः मुखं। तत् किं भवति? अगजाननम्। अगः इति आसीत्, अनन्तरम् अगजा इति जाता पदम् एवम् अभवत्। इदानीम् अगजाननम्। अनन्तरं चतुर्थपदं किं भवति? अगजानन पद्मम्। अगजायाः आननं कथम् अस्ति? पद्मम्। अत्र अगजाननम् एव पद्मम्। तत्र एव इति you are emphasizing that it's a metaphor.
Parvati's face is a lotus. You can even put a simile here. Agajananam Padmam Iva. You can even put Iva also. That depends on the context with which the poet is trying to describe. Agajanana Padmam ityukte Agajananam eva Padmam. Anantaram Agajanana Padmarkaha. Idanim kim abhavat? Agaha, Agaja, Agajananam, Agajanana Padmam jatam. Idanim Agajanana Padmarkaha. Agajanana Padmasya Arkaha. Arkaha kaha Suryaha. Suryaha kim karoti? Yada Suryodayaha bhavati tada kamalam vikasati. Tatha Parvatyaha mukham kamalam. Matuhu mukham kamalam iva kamalam eva. Kaha Suryaha matuhu mukha kamalam vikasati putraha. Parvatyaha putraha Ganeshaha. Ganeshasya mukha darshanena eva Parvatyaha mukha kamalam vikasati. Ataha he is the son for the lotus-faced Parvati. That's the English meaning here. But when you know each word how that has been coined, and when you recite this shloka, then bhavatam netrayoho puratah Parvatyaha sundara mukham tatra tasyaha puratah Ganeshah asti matuhu ananda janakaha nandanaha. Ataha Nandana iti Devaki Nandanaha Parvati Nandanaha Yaha Anandam Dadati iti arthaha bhavati. Ataha he is the son, S-O-N as well as S-U-N. The son who brings joy to the mother's face. Who else can bring that joy other than a worthy son? Ataha Agajanana Padmasya Arkaha Eshaha Ganeshaha. Evam Agajanana Padmarkaha iti tavat paryantam samasaha. Anantaram Agajanana Padmarkam, Agajana Padmarkena, Agajanana Padmarkasya, whichever vibhakti, whatever you want. If you want to say Avanai, Avanaka, Avanal, whatever, Tena, Tasmai, Tat Sarvam Anantaram, Tad Yojayitva, Tasya Tat Shabdasya Pullingasya va Strilingasya va yojanena, you will get the other form. Aham Tadrisham Ganesham Vayam Upasmahe. Anantaram Gajananam iti asti. Gajasya Ananam Iva Ananam Yasya Saha. Gajasya Ananam Iva na bhavati. Yataha tasya dehaha manushya dehaha eva asti. Kevalam mukham gajasya ananam iva asti. Ataha gajasya ananam iva ananam yasya saha, because we are using this as an adjective to Ganesha. This Bahuvrihi Samasa, this is the name of that Samasa. Different names are there for each Samasa. As you keep combining different words in different patterns, there are different names given to them. Chinta mastu tad vishaye adhikam na vadami kevalam aham udaharana dvara darshayami. Ataha ye samasam na jananti idam idanim samskritam shrotum agataha kripaya bhitya na dhavantu evam asti chamatkaraha ekam padam katam aneka padaihi eki bhavati iti darshayitum ichchami. Gajananam ityukte gajasya ananam. Ananam ityukte mukham iti uktavati. Gajavadana, gajavaktra, tat sarvam bhavati. Kavihi kim karoti? Tatra chandonugunam yatra idanim chatvari aksharani avashyakani chet gajananaha. Gajavadana pancha aksharani avashyakam chet saha tasya kavita chaturyena. Anantaram samaya spurtya. The poet will not, when he is about to compose a poem, he will not have all these mathematical calculations in the mind. That is pratibha, that will come on its own. He would have it inside. That by default, that poetry, that skill in him will make him compose all that. Anantaram aharnisham.
अहः इत्युक्ते डे, मध्याह्नः, सप्ताहः, सप्तदिनानां, a week is called as a saptaha. अहर्निशम् is day and night इत्युक्ते किं भवति? डे and night, round the clock. अहं गणेशं सर्वदा स्मरामि इति वक्तुम् इच्छति भक्तः, अतः अहर्निशम् इत्युक्ते सर्वदा. This is again one more compound where just two words are, no adjective or anything. Day and night, that's all. Tatra evam bhavati. Anantaram anekadam, anekadantana tatra anekadam, anekadaha iti padam, aneka varan dadati. The iti padasya, the iti aksharam yada namapadena saha evam like a suffix when it is attached, that gives the meaning as dadati. For example, the cloud is called as varidaha. Just as I gave the example of a lotus, varija, you can start creating your own words by putting dadati and that the to water. All those become the names of cloud. Varidaha, Ambudaha, Neeradaha. There Varija, Ambuja, Neeraja, they were lotus. Here it is the cloud that gives water. So atra anekan varan dadati iti anekadaha. Tam avanannu, avanai, anekadaha, tam anekadam. It becomes anekadam. Then ekadantam, as he has one tusk, ekadantaha iti tasya visheshanam ekadantam. So all these are visheshanas. Agajanana padmarkaha, gajananaha, anekadaha, ekadantaha, tadrisham tam vayam upasmahe. So in all stotras usually भगवतः विशेषणानि भवन्ति. एवमस्ति इदानीं या कुन्देन्दु तुषारहारधवला, तत्रापि पश्यतु दीर्घपदानि. कुन्देन्दु तुषारहारधवला, या केवलं या इति पदं पृथक्, सेपरेट. The rest is one word. Kundendu tushara hara dhavala. Again, ya shubhravastranvita, ya veena varadanda mandita kara. यदा स्त्रीलिंगे वदामः वरदः इति पुल्लिंगे अस्ति, वरदा इति स्त्रीलिंगे भवति. सा मां पातु सरस्वती भगवती, निःशेष जाड्यापः, तदपि एकपदम्. अतः समासपदानां मध्ये पदच्छेदः न अनर्थः, तथा न करणीयम्. You cannot break the samasa in whichever way you want. Therefore, पदच्छेदकरणसमये भाषाज्ञानम् अतीव आवश्यकम्. एवमेव अन्यानि उदाहरणानि अत्र दर्शितवती. प्रायः सुभाषित कक्षां ये गतवन्तः तेषाम् एतत् वेङ्कटेश स्तोत्रे रजनीकरचारु मुखाम्बुरुहम् अवनीतनयाकमनीयकरं रजनीकरचारु मुखाम्बुरुहम् रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये. एवं भवति. अत्र पश्यतु, भाषा चमत्कारं प्रतिपदम् आस्वादयन्तु, अनन्तरम् अतीव सुलभं भवति. अत्र रजनीकरचारुमुखाम्बुरुहम्. रजनीकरः इति चन्द्रस्य विशेषणं. रजनी इत्युक्ते रात्रिः. रात्रिं करोति इत्युक्ते दोषाकरः इत्यपि अस्ति. दोषा इत्युक्ते रात्रिः. रजनीकरः चन्द्रः. चन्द्र इव चारु, अतीव सुन्दरं. मुखम् अम्बुरुहम्. अम्बुरुह, अम्बु इत्युक्ते जलम्. Amburohati, rohati is to grow. Amburuha is the name of a lotus. Sarasiruha, Amburuha. Again, all these. Amboruha. So, Rama has the beautiful face of a moon. To tell that, the poet has used this word, Rajanikara Charu Mukhamburuham. Mukha Amburuham. His face is like that of the full moon. Ramachandra iti tasya sambodhanam asti, tasya eva bhinna prayogah. Anantaram Rajanichara Raja Tamo Mihiram.
रजनीचरः, रजनी पुनः अगेन रात्रिः, चरति रजन्यां चरति, रात्रौ निशाचरः। ये रात्रिकाले चरन्ति ते सर्वे इदानीन्तनकाले ते सर्वे रजनीचराः इति। अस्माकं पुत्रः वा पुत्री वा ते अपि रजनीचराः एव, अतः तेषां राक्षसगणे वक्तुम् अनुचितं भवति, क्षम्यताम्। अत्र रजनीचर राजा, रजनीचराणां राजा कः? राक्षसराजा कः? रावणः। रावणः कथम् आसीत्? तमः, स एव अन्धकारवत् आसीत्। अंधकारः किं करोति? ज्ञानं सर्वं नाशयति। तादृश रावणराज्ये सर्वे बहु भीताः, किमपि ते बहु त्रस्ताः। अतः रजनीचर राज तमो मिहिरं, मिहिरः इत्युक्ते सूर्यः, पुनः अर्कः इति तत्र आसीत्, मिहिरः। रामः कथम् आगतः? रावण इति राक्षसराजस्य राक्षस राजः कः? यः अन्धकारः इव आसीत्, तमः इव आसीत्, तादृशस्य मिहिरवत्, यथा सूर्यस्य प्रकाशेन अन्धकारस्य नाशः, तत्र विकासनं न भवति। पद्मं किं भवति? सूर्यस्य प्रकाशेन विकसति। अत्र सूर्यस्य प्रकाशेन अंधकारः नश्यति। अतः रजनीचर राज तमो मिहिरं, मिहिरः इति पदम् अनन्तरं तं, तस्मै, अन्यविभक्तयः एकपदं यदा भवति तस्य अन्यविभक्तयः तत्र योजयितुं शक्यते। अनन्तरं कमलायत लोचन लोकपते, एतदपि सम्बोधनं। कमलं, कमलं, पद्मम्, एतत् सरसीरुहं, कमलम्, आयत, वेरी ब्यूटिफुल, आयत इस् दीर्घ, लोचन लोकपते, Rama's eyes are as beautiful as the lotus petals. Kamal ayata is the dairghyam. So that's in Saundarya Lakshana, Samudrika Lakshanam, broad, long eyes. They say Akarna, even Lalita in Saundarya Lahari Dhyana Shloka, Akarna Dirghanayanam. Karna etat Akarna Dirghanayanam. It's a mark of beauty. The eyes should touch in the sense, and in the side glances as if they are touching the ear with the lashes and all. Kamalayata lochana lokapate, lochanam, nayanam, netram, evam amarakoshasya adhyanena प्रायः अमरकोशः अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता इति संस्कृत अध्ययनस्य ये ग्रन्थद्वयमपि आरंभिक पाठः भवति स्म। वयं तु एवमेव साक्षात् वी वांट, दिस इज तत्र पार्वती वदति खलु लघु केनोपायेन लघुना इति, वी वांट एवरीथिंग इन्स्टेंट फूड, इन्स्टेंट नॉलेज, एवरीथिंग। किन्तु प्रयत्नं कुर्मः, तत्र स्वारस्यं किञ्चित् तत्र किम् अस्ति इति ज्ञात्वा अनन्तरं पठामः, तदा किं भवति, यदा स्तोत्राणि वदामः तदा आनन्दः अनुभूयते। I told these stotras, all these whatever you do, they are all mental food. Just as we need physical food to keep our body fit and healthy, we need mental food. Equally, that's very important. Kamalayata lochana lokapatihi. Atyanta sundara netravan saha lokapatihi jagadishwaraha. Lokapate iti tasya sambodhanam. Rama has been addressed as Kamalayata lochana lokapate. Or it can be to Srinivasa also, who is none other than the avatara of this Vishnu or Narayana. Like this, samasas play a very, very significant role in Samskrita literature. Atra Gadya Bhage Vedanta Deshikanam Raghuveera Gadye एतादृशानि बहूनि उदाहरणानि भवन्ति। यदा अहं संस्कृत भाषया एतेषाम् अर्थं वदामि, संस्कृतेन तु वक्तुं शक्यते, किन्तु आङ्ग्लभाषया सर्वेषां पदानां यदा वदामि तत्र स्वारस्यमेव न भवति। प्रथमं
मम आङ्ग्लभाषा तादृशी नास्ति। यदि अहम् अन्यम् अनुवादं पठित्वा अन्तर्जालद्वारा किमपि तद् साक्षात् डौन्लोड् कृत्वा यदि वदामि, प्रायः तादृश आङ्ग्लभाषायाः प्रयोगं वयं न कुर्मः. We don't use those words in our daily language. So it's very easy if you relate it to simple Samskrita, paryaya padani, the synonyms, and then enjoy. That is why all these prior preparation I'm telling before we start the Gadya. So यदा अहम् एकैकस्य पदस्य अर्थं वदामि, यदि आवश्यकं, first I request all of you to download this Gadya Bhaga. Raghuveera Gadyasya PDF tat sarvam bhavati. Take a copy of that hard copy and insert a few blank pages. Those who want to know each and every word, of course, everything will be uploaded by Vyoma. किन्तु भवतां समीपे तत् सर्वं भवति, भवतां यथा सौलभ्यं तथा तमिळ् भाषया लिखितुम् इच्छन्ति वा अथवा अन्य कन्नड भाषया, तत् सर्वं भवतां पुस्तके तत् सर्वं भवति. प्रथमं यदा स्तोत्रं वदन्ति तदा अर्थानुसन्धानेन वदन्ति चेत् तत् मनसि भिन्नः आनन्दः भवति. अतः एतत् सर्वं कृपया कुर्वन्तु. अद्य केवलं प्रथमश्लोकस्य आरम्भं करोमि, यतः परश्वः दीपावली उत्सवः. दीपावली दीपस्य उत्सवः. दीपः ज्ञानं द्योतयति, अस्माकं मनसि ज्ञानं. दीपः is always associated with knowledge, and ajnana is associated with andhakara. Therefore, we'll meditate upon Lord Rama, who is the remover of this ignorance, the darkness called as ignorance. Ataha etat pratama tatra kevalam आरंभे एकः श्लोकः अस्ति, अन्ते श्लोकद्वयम् अस्ति. अनन्तरम् एकैक सम्बोधनम्. all the other sentences are sambodhanam in the sense each is addressing Rama. So sometimes I have jaya jaya iti arambah bhavati, sarvesham sambodhananam anantaram punaha jaya jaya. Each sambodhana will be followed with it's understood like, for you, victory to you, O Lord, victory to you, O Lord, who is like this, who is like that, like different attributes or different heroic deeds of Rama are captured here. Astu prathama shlokam patitva etasya artham vadami. Jayatyashrita santrasadvanta vidvamsanodayaha prabhavan sitaya devya परमव्योम भास्करः. पुनः प्रायः बृन्दया यत्र यत्र महाप्राणाः सन्ति तत्सर्वम् अत्यन्त समीचीनतया पाठितं. ये न जानन्ति यत्र महाप्राणः अस्ति ध्वान्त विध्वंसनोदयः प्रभा भास्करः. भा इति प्रकाशं सूचयति, शोभा, प्रभा, विभा, आभा तथा. जयत्याश्रित संत्रासध्वान्त विध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योम भास्करः. अत्र श्रीरामस्य प्रथमं नमस्काराः. जयति इति एतस्य आरम्भः भवति. सामान्यतया यस्य कस्यापि काव्यस्य आरम्भे मङ्गलपदं भवेत्. मध्ये मङ्गलम्, अन्ते मङ्गलम् इति शास्त्रकाराः एतत् सर्वं वदन्ति. अतः जय इति सामान्यतया एतत् तमिळ् आಳ್वार् पाशुरेषु अपि तथा तेषां पल्लाण्ड् तथा भवति. भगवतः अपि जयकारः जयतु जयतु देवो तथा मुकुन्दमाला स्तोत्रे तथा अस्ति. इत्युक्ते भक्तः एषः भगवान् सर्वेश्वरः एतत् सर्वं करोति,
सः सर्वदा जयतु इति आशिषा पितृस्थाने अथवा मातृस्थाने स्थित्वा तथा वदति। अत्रापि मङ्गलपदेन आरम्भः भवति। अन्वयः एवं भवति, आश्रितसन्त्रासध्वान्त विध्वंसन उदयः देव्या सीतया प्रभावान् परमव्योम भास्करः जयति। जयति इति क्रियापदम् अन्ते भवति। एतत् सर्वं भास्करस्य विशेषणम्। आश्रितसन्त्रासध्वान्त विध्वंसनोदयः। आश्रिताः इत्युक्ते के? ये भगवन्तं त्वमेव अन्यथा शरणं नास्ति त्वमेव शरणं मम इति ये शरणागताः। आश्रित सन्त्रास, सन्त्रास सम्यक् त्रासः, अतीव कष्टं, येषाम् अतीव भव भय संसार सागर संसार भीकर वृक्ष एवं बहुधा संसारस्य वर्णनम् अस्ति। एवं आश्रित सन्त्रास ध्वान्त, ध्वान्त इत्युक्ते अंधकार, अंधकारस्य विध्वंसन उदयः। विध्वंसन इत्युक्ते नाश, नाशं कर्तुम् उदयः, तस्य आविर्भावः, सूर्योदयः। कीदृशः सूर्यः एषः? परमव्योम भास्करः। परमव्योम, परमव्योम इत्युक्ते परमपद अथवा वैकुण्ठे विराजमानः इत्युक्ते नारायणरूपेण यः अस्ति परमव्योम्नि सः भास्करः सूर्यः इदानीं देव्या सीतया प्रभावान्, तयोः अविनाभावसम्बन्धः अस्ति। वाल्मीकि महर्षिः अपि शशांकेनेव रोहिणी इति वदति, जस्ट as the moon and the moonlight तथा। अनन्तरम् अत्रैव सुन्दरकाण्डे भास्करेण प्रभायत, सा वदति अहं कथम् अस्मि इति हनुमन्तं वदति। यथा भास्करेण सूर्येण प्रकाशः कदापि पृथक् कर्तुं न शक्यते, तथा सीतादेवी अस्ति, तथा तादृश्या सीतया प्रभावान् यः कान्तिमान् अस्ति तादृशः परमव्योम भास्करः जयतु। तस्य जय सर्वोत्कर्षेण सः जयं भवतु। शरणागतानां भयरूपस्य अन्धकारस्य नाशनार्थम् आविर्भूतः देव्या सीतया द्युतिमान् परमपदे विराजमानः सूर्यरूपी श्रीरामः सर्वोत्कर्षेण वर्तते इति अस्य श्लोकस्य अर्थः। Victory to him, victory to that Lord Sri Rama, who is the destroyer of fear, of darkness, of those who surrender to him, and who indeed is the sun shining over the supreme world of Sri Vaikuntha, and whose halo is none other than Devi Sita. Just as the light has the halo surrounding that, you cannot separate it. तथा सीतारामयोः अविनाभाव सम्बन्धः अस्ति। वाल्मीकि महर्षिः अपि गृहस्थाश्रमस्य अत्यन्त he brings out that's the highest order he also feels। तादृश भास्करः अस्माकम् अज्ञानं दूरीकृत्य सर्वेषु दीपावली अस्माकं मनसि ज्ञानप्रकाशं विदधातु इति प्रार्थये। सर्वेभ्यः दीपावली महोत्सवस्य शुभाशयः। प्रायः परश्वः कक्षा न भवति। The notice will be sent, but those who have attended, you can pass on this to your friends also who are attending. So बुधवासरे पर्वदिनं दीपावली नरकचतुर्दशी उत्सवः अस्ति तद्दिने, अतः कक्षा न भवति। पुनरेकवारं सर्वेभ्यः दीपावली उत्सवस्य दीपावली पर्वणः शुभाशयाः शान्तिमन्त्रेण समापयामः। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमद्वेंकटनाथाय वेदांत गुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
ओम शांति शांति शांतिः। धन्यवादाः। शुभरात्रिः। अग्रिम सोमवासरे पुनर्मिलामः सार्ध 6:00 प्रश्नाः। अस्तु, प्रश्नाः इदानीमेव प्रायः न भवन्ति, अनन्तरं यदा आरम्भं करोमि तदा भवति। अन्ते 10 निमेषेषु प्रतिदिनं 20:07 अहं स्थगयामि। यदि कुत्रचित् संशयः अस्ति तदनन्तरं तस्य संशय निवारणं तदा कुर्मः। अतः अद्य तु प्रायः धन्यवादाः।